सर्वेभ्यः नमस्कारः। अद्यतनकक्षायाः आरम्भं कुर्मः। तत्र सर्वादौ मङ्गलम्। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः स श्रिये च। अस्माभिः गते पाठे यत् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यं ग्रन्थं पठन्तः स्मः। अस्माकं क्रमे अस्य ग्रन्थस्य तावत् षष्ठः पाठः गतपाठः प्रवृत्तः अभूत्। अस्मिन् षष्ठे पाठे वयं सर्वादौ तावत् तत्र अजरा अमरा देवाः त्रिदशा विबुधाः सुराः सुपर्वाणाः सुमनसः त्रिदिवेशा दिवौकसः इति एतस्य तत्र सप्तमस्य श्लोकस्य ये सन्ति शब्दाः तेषां शब्दानां व्याकरणदृष्ट्या व्युत्पत्तिं तेषाम् अर्थचिन्तनं च कृतवन्तः। यद्यपि प्रधानः अर्थः तु स्पष्ट एव यत् तत्र प्रधानः अर्थः तु स्पष्ट एव यत् एतेषां शब्दानां प्रयोगः देवः इत्यर्थे भवति। परन्तु कथं देवत्वं गम्यते, अस्य शब्दस्य व्युत्पत्तिगतः अर्थः कः, सः अपि विषयः अस्माभिः अत्र चर्चितः। ओह, मया रिकार्ड् आन् न कृतमस्ति वा? क्षणमेकं। तर्हि तु रिकार्ड् आन् अस्ति खलु? पॉज रिकॉर्डिंग स्टॉप। आम् महोदय। रिकार्ड् आन् एव अस्ति खलु? आम् आम्। आम्। अत्र तु मीटिंग इज बीइंग रेकॉर्डेड इति एव दृश्यते। हाँ हाँ, तदेव तदेव। कस्यचन सन्देशः आगतः। कस्य आगतः? वंशी। एवं वा? अस्तु, वंशी महोदय प्रेषितवती वा? अस्तु। अहं रिकार्डिंग् स्थापितवान् अस्मि। तथापि उत्तमं। अस्तु। कदाचित् विस्मृतं यदि भवति तर्हि श्रमः गच्छति। नाम यद्यपि तस्य प्रयोजनमस्ति, परन्तु बहवः, अहं जानामि, अस्मिन् समूहे बहवः सन्ति तादृशाः येषां पठितुं महती इच्छा अस्ति, परन्तु रविवासरः खलु। एकं रविवासरमपि यदि परिवाराय न दद्मः तर्हि गृहे बहुविधाः समस्याः जायन्ते। अतः तेऽपि पश्चात् एतत् शृण्वन्ति इति कृत्वा रिकार्ड् अपि कुर्मः। अस्तु, भवतु नाम। दवे षष्ठ एष पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे सप्तमः पाठः अमरकोशस्य आरब्धः भवति। तत्र अष्टमं श्लोकमादाय वयं चिन्तनम् आदौ करिष्यामः। महोदय, आम् आम् पूर्वं आम्। संशयः अस्ति। वदतु। तत्र दिवौकसः दिवोकसः इति रूपद्वयमपि साधु इति कुत्रापि दृष्टं मया। आमाम्। वृद्धि कथ किमर्थं, गुणः किमर्थं? तत्र दिवः दिवम् ओकः येषाम् इति खलु वयं व्युत्पत्तिं कुर्मः। आम् आम्, सम्यक् सम्यक्। दिवम् ओकः येषाम्। अत्र यदि तु अस्माभिः दिवशब्दः अकारान्तोऽपि अस्ति, तद्दिने पश्यन्तु, अहं तत्र दर्शितवान् आसं, तदेव पुनः दर्शयामि, इतोपि स्पष्टता भविष्यति। क्षणमेकं। कुत्र गतम्? अत्र अस्ति। आम्। अजर अमर देव त्रिदश विबुध सुर सुपर्वाण सुमनस त्रिदिवेश दिवौकस। नवमः शब्दः खलु एषः। अत्र पश्यन्तु तर्हि। हा, दिवम् ओकः येषां दिवौकसः। दिवशब्दः अदन्तः, अत्र अवधानं कुर्वन्तु। दिवश अदन्तः भवति चेत् दिवौकसः आमां, इति। तदा तु वृद्धिः भविष्यति, परन्तु दिवशब्दः वकारान्तोऽपि अस्ति। तत्तु प्रातिपदिकं खलु।
तत् प्रातिपदिकम्। धातु खलु? न न, परन्तु पश्यन्तु, धातूनामपि वस्तुतः प्रातिपदिकानां मूले कः भवति? धातुः एव भवति। सर्वस्यापि लौकिकस्य वैदिकस्य वा शब्दराशेः मूले धातुरेव भवति। परन्तु पाणिनीयक्रमे अथवा पाणिनीयक्रमः अपि पश्चात् भवति। ततः अपि पूर्वं तत्र वाङ्मये तादृशाः शब्दाः भवन्ति ये धातुवत् एव दृश्यन्ते। तेषां तत्र मूलतः धातुरेव स्वीकरणीयं भवति, पश्चात् तेषां वयं प्रातिपदिकत्वं निर्मामः। उदाहरणाय भू इति धातुः अस्ति। भू धातोः वयम् एकं प्रत्ययं कुर्मः, क्विप्। सः क्विप् प्रत्ययः तत्र सर्व सर्वलोपी भवति, कृत् प्रत्ययः च भवति। अतः कृदन्तत्वात् तस्य प्रातिपदिकसंज्ञा भवति। प्रत्ययः लुप्तः भवति, परन्तु तस्य अदर्शनमेव भवति। वस्तुतः सः प्रत्ययः तत्र अदृश्यरूपेण, इण्डिविजुवल् रूपेण वा तत्र भवति सः प्रत्ययः। अतः भू एतस्य प्रातिपदिकसंज्ञा भवति, ततः तत्र सुबुत्पत्तिः अपि जायते। अतः भूः, भुवौ, भुवः इत्यादीनि रूपाणि निर्मीयन्ते यदा भूशब्दस्य, भू इत्येतस्य शब्दस्वरूपस्य अस्माभिः प्रातिपदिकत्वं निर्मितं भवति तदा। यदा तु भूधातोः प्रातिपदिकत्वेन परिवर्तनं न क्रियते, शुद्धः स धातुरेव भवति, तदा तु भवति भवतः भवन्ति इत्येवं रूपाणि भवन्ति। तद्वदेव दिवशब्दस्य विषये अपि अस्ति। तत्र दिवशब्दः यदा क्विबन्तः प्रातिपदिकत्वेन विवक्ष्यते तदा तदेव द्यौः, दिवौ, दिवः एवं रूपाणि भवन्ति। यदा धातुत्वेन विवक्ष्यते तदा दीव्यति, दीव्यतः, दीव्यन्ति इत्यादीनि रूपाणि भवन्ति इति तत्र विवेकः करणीयः महोदय। तद्वदेव प्रकृतेपि यदि अकारान्तः दिवशब्दः स्वीकृतः तदा तु वृद्धिः भविष्यति। अकारान्तस्वीकारेपि दिवधातोः अच् प्रत्ययः कश्चन अथवा व्याकरणं भवति तत्र, तदा तु वृद्धिः भविष्यति। यदि अकारान्तः अस्ति तदा तु तत्र नाम वकारान्तः अस्ति तर्हि तु वृद्धिः न भविष्यति। तदा सामान्येन अजहीनं वर्णं परेण संयोज्यम् इत्येव भविष्यति। किञ्च पररूपम् अहं किञ्चन न पश्यामि अत्र, यतोहि तत्र ओत्वोष्ठयोः समासे वा इति एकं वार्तिकं पठ्यते पररूपशास्त्रसमये। तर्हि तत्र स्थूलोतुः, स्थूलौतुः इति रूपद्वयं भवति, बिम्बोष्ठः, बिम्बौष्ठः इति रूपद्वयं भवति। नाम विकल्पेन पररूपं भवति, पक्षे वृद्धिरपि भवति। परन्तु अत्र तु तथा नास्ति। अत्र तु नाम व्याकरणस्य अनुशासनमपि तादृशं न दृश्यते येन वयं दिव इति अकारान्तात् शब्दात् ओकारे परे पररूपं कर्तुं शक्नुयाम इति। अतः अत्र पूर्वोक्तरीत्यैव समन्वयनं करणीयम्। एकक्षणं महोदय, आगच्छामि, एकक्षणम्। मन्तव्यः। आम्, तर्हि एवं रीत्या अत्र समन्वयनं करणीयम्। अस्तु महोदय। आं महोदय, धन्यवादः। अस्तु। हा, अद्य अस्माकं पुरतः अष्टमः श्लोकः वर्तते, अस्माकं क्रमे च सप्तमः पाठः वर्तते। पश्यन्तु, देवनामानि इमानि भवन्ति आहत्य षड्विंशतिः इति अस्माभिः तत्र दृष्टमासीत्। ततः आदितेयादिविशदो लेखा अदितिनन्दनाः, आदित्यारिबभो स्वप्ना अमर्त्या अमृतान्धसः इति एषः श्लोकः। अस्मिन् श्लोके आदितेय इति अकारान्तः शब्दः पठितः, दिविषद् इति दकारान्तः शब्दः पठितः, लेख इति अकारान्तः शब्दः, अदितिनन्दन इत्यपि अकारान्तः शब्दः, आदित्य इत्यपि अकारान्तः शब्दः, ऋभवः एषः अत्र ऋभु इति उकारान्तः शब्दः अस्ति।
यथा मया उक्तमासीत् बहुवचने निर्देशः कृतः अस्ति उकारान्त यथा गुरवः इति भवति तद्वत् ऋभवः। अस्वप्न इत्यपि अकारान्तः शब्दः, अमर्त्य इत्यपि तत्र अकारान्तः शब्दः भवति, अमृत इत्यपि एकक्षणम् अमृतान्धस् इति सकारान्तः शब्दः भवति, एकमेव पदमिदं भवति अमृतान्धस्। सम्यक्। एवं पदपरिचयः मया सामान्येन अत्र कृतः। इदानीम् एतेषां व्याकरणदृष्ट्या किञ्चित् किञ्चित् चिन्तनं वयं कुर्मः। सर्वादौ आदितेया इत्यत्र यः आदितेय इति शब्दः अस्ति सः कथं मूलतः सिद्धं भवति इति। मूलतः नाम मूलतः इति शब्दप्रयोगे मम अभिप्रायः तत्र कः धातु नाम धातुतः आरम्भः क्रियते कस्यापि शब्दस्य निर्माणं। तर्हि तत्र आदौ उच्यते, अत्र पश्यन्तु किं कथयति। नयः इतः इतः पश्यन्तु, नयः दाञो दितिः इति शाकटायनः, शाकटायनाचार्यः, शाकटायनव्याकरणम् अधुनापि उपलब्धम् अस्ति, उपलभ्यते, अन्तर्जाले अपि अस्ति, स्थूलपुस्तकानि अपि अस्य व्याकरणस्य सन्ति। शाकटायनव्याकरणे तत्र अदितिशब्दस्य साधनाय, यतः अदितिशब्दः आदौ साधनीयः भविष्यति, तदनन्तरम् आदितेयशब्दः सिद्धः भविष्यति। प्रसङ्गः श्रूयते खलु, कथाः श्रूयन्ते, अदितेः अपत्यानि अथवा अदितेः पुत्राः आदितेयाः अथवा आदित्याः नाम देवताः इति। तर्हि नयः नाम नयपूर्वकः यः दाय धातु, दाय नाम डुदाय धारण पोषणयोः एकक्षणं दितिभिः, एतत् रैट् केन कृतम्, अस्तु, तथा मध्ये न कुर्वन्तु, अस्तु आगच्छामि। नयो दायो डितिः न, करणे क्लेशः नास्ति, परन्तु मम तत्र अन्यत्र अन्यथा अवधानं गच्छेत्। अस्तु, तद् आप्शन् क्लोस् कर्तुम् अहम् इतोपि न ज्ञातवान्, क्षन्तव्यः। मध्ये कृपया एतद् रेखाविन्यासः अपि न भवतु, अहं तद् न ज्ञातवान् एतावता, अतः चिन्ता, तद् पश्चात् कदाचित् कस्यचित् एक्स्पर्ट् सकाशात् ज्ञात्वा तद् आप्शन् क्लोस् करिष्यामि। प्रकृतम् आगच्छामि। अस्तु, नयो दायो डितिः नाम नय उपपदात्, नय उपपदे सति अथवा नयपूर्वकः यः दुदाय धारणपोषणयोः इति धातुः अस्ति, तस्मात् डिति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति। तर्हि न दा इति डिति एतस्य किम् अवशिष्यते, इति ड एतस्य इति संज्ञा भवति। दाय इत्यत्र ञकारस्य इति संज्ञा भवति, वस्तुतः डु इत्यपि अत्र अनुबन्धः भवति, तस्यापि आदिनीटुडवः इत्यनेन इति संज्ञा भवति, लोपः च भवति। नयः तु यः न अवशिष्यते, हु इस् दिस्, PC राजू महोदय, कृपया मध्ये टिक् मा करोतु महोदय, प्रार्थये। अस्तु, प्रकृतम् आगच्छामि। तर्हि नयो दायः डितिः, नयपूर्वकात् दा धातोः डिति प्रत्ययः भवति इत्युच्यते खलु। तर्हि नयः अ अवशिष्यते, न लोपो नयः इत्यनेन तस्य लोपः भवति। अ दा इति डिति एतस्य किम् अवशिष्टम्, इति, यतः डकारस्य इति संज्ञा भवति। तर्हि डित् प्रत्यये परे पाणिनीयशास्त्रे तु सूत्रमस्ति, किं, टेः अनेन टिलोपः भवति। शाकटायनशास्त्रे किं सूत्रं स्यात् इति तु शाकटायन व्याकरणमेव द्रष्टव्यं, परन्तु मया शाकटायनव्याकरणं दृष्टम् अस्ति। बहुषु सूत्रेषु समानता अस्ति तत्र, भवतु, चिन्ता नास्ति, अत्र आगच्छन्तु। तर्हि टेः अनेन सूत्रेण दा इत्यत्र यः अस्ति टिभागः, सः कः, आ इति, तस्य लोपः भवति। अतः आ द, क्षन्तव्य, अ द इति मेलयामः यदि, अदितिः इति अत्र रूपं सिद्धं भवति। वस्तुतः कृतप्रत्ययः एषः इति, अतः कर्तृर्थे स्यात्। तर्हि आहत्य अर्थः कः स्यात् अत्र, न ददाति इति अदितिः, या न ददाति। इदानीं किं न ददाति, किं ददाति इति तु तत्र ऐतिह्यं द्रष्टव्यम्। अपि च एकः विषयः मया अत्र वक्तुम् इष्यते।
कदाचित् अ, नाम प्रकृतिप्रत्यय अर्थः तस्मिन् नामनि पूर्णतया सङ्गतः भवेत् इति आवश्यकं नास्ति। अर्थात् प्रकृतिप्रत्ययः यः कल्प्यते कस्यचित् शब्दस्य, तेन तादृशः एव अर्थः निर्गम्यते इति नास्ति। नाम अन्वर्थत्वं न भवति कदाचित् नाम्नः। सम्यक्। नाम इदानीं यथा अहम् अस्मि जयकृष्णः, कदाचित् जयकृष्णः एतस्य यदि प्रकृतिप्रत्ययार्थः यथा अस्ति सः यदि मयि न सङ्गच्छते, उदाहरणाय जयकृष्ण इति नाम्नः कथं विग्रहः भवितुमर्हति? जयः नाम तत्र जिजये इति धातोः भावे अच् प्रत्ययः भवति जयः, विक्ट्री इति अर्थः भवति खलु। कृष्णः, कर्षति मनः इति कृष्णः। समासः कृतश्चेत् जयप्रदः कृष्णः, यः जयं प्रददाति तादृशः कृष्णः जयकृष्णः भवति। परन्तु तादृशः मयि तु एकोऽपि गुणः नास्ति, न स्यात् अथवा न भवेत् यदि, तर्हि एषा संज्ञा अन्वर्थसंज्ञा न भविष्यति। तर्हि अस्याः संज्ञायाः कः अर्थः ग्राह्यः? तर्हि जयकृष्ण इति संज्ञायाः अर्थः अहमेव ग्राह्यः, यः अत्र भाषमाणः अधुना, यस्य पञ्चभूतनिर्मितशरीरविशेषः चेतनया अ, अधुना भाषमाणः वर्तते, सः एव अर्थः भविष्यति। तर्हि तर्हि तत्र व्युत्पत्तिगतः अर्थः न भविष्यति। एवमेव कदाचित् वयम् अदिति इत्यादिषु नाम बहुधा बहुप्रकारेण व्युत्पत्तिः शक्यते, परन्तु सा व्युत्पत्तिः कदाचित् अन्वर्थत्वं भजेतैव इति अपेक्षितं नास्ति, क्वचित् भजते अपि। अस्तु, तर्हि इति शाकटायनव्याकरणे अस्ति, परन्तु अग्रे कथयति अपरमपि प्रकारं श्रीमान् भट्टोजि क्षन्तव्य भानुजिदीक्षितमहोदय, भट्टोजिदीक्षितस्य पुत्रस्य पुत्रेण रचितां व्याख्यां वयं पठन्तः स्मः। अतिप्रसिद्धा व्याख्या अस्ति। सः अन्यतपि प्रकारम् अत्र कथयति, अङ्गीकरोति। नाम शाकटायनेन या व्युत्पत्तिः उक्ता तां व्युत्पत्तिमपि अङ्गीकुर्वन्नस्ति, किञ्च तत्र अन्यमपि प्रकारं तत्र निर्दिशति, यद्वा द्यति। नाम दो इति धातोः लट्लकारे प्रथमपुरुषस्य एकवचने द्यति इति रूपं भवति। द्यति या नाम द्यति इति दितिः, न द्यति सा अदितिः। तर्हि अत्र कः धातु? दो अवखण्डने दैवादिकः धातुः भवति, अवखण्डनार्थकः धातुः भवति। अस्मात् धातोः तिच् च संज्ञायाम् इत्यनेन तिच् प्रत्ययः भवति। तिच् इति प्रत्ययस्य ति इति अवशिष्यते। दो ति पुनः अत्र धातोः आत्वमपि भवति, आदेच उपदेशेषि इत्यनेन ओकारस्य आकारः भवति, दा ति। सम्यक्। तर्हि द्यति स्यति मास्थामि तिकिति इति एकं पाणिनीयं सूत्रं, तेन सूत्रेण द्या एतस्य आकारस्य इकारः जायते। हा एकक्षणं, न क्षन्तव्यं, द्या इति नासीत्, दा इति आसीत्। दो एतस्य ओकारस्य आकारः कृतः खलु, दा ति। तर्हि द्यति स्यति इत्यादि सूत्रद्वारा दा एतस्य आकारस्य इकारः जायते, द इति दिति इति जायते। तर्हि दितिः इति रूपं सिद्धं। तर्हि अदिति इति साधनीं चेत् दिति भिन्ना अदितिः, अथवा तदेव न दितिः अदितिः। न दितिः इत्यस्य अत्र अर्थतः सङ्कलनं कृतं, नाम दिति भिन्ना। दिति दितिः या नास्ति तस्याः अपेक्षया या भिन्ना अस्ति सा अदितिः अस्ति। समीचीनम्। अदिति इति शब्दः यदा सिद्धः तदा अधुना अदित्याः अपत्यानि इति अर्थे तत्र अग्रे प्रत्ययः करिष्यते, ढक् प्रत्ययः। केन? स्त्रीभ्यो ढक् इत्यनेन। सम्यक्। स्त्रीभ्यो ढक् इत्यत्र नाम स्त्री प्रत्ययान्तेभ्यः ढक् प्रत्ययः भवति अपत्यार्थे इति अस्य सूत्रस्य अर्थः भवति। अतः आदौ अत्र किं क्रियते? क्तिच् प्रत्ययान्तः यः ति इति प्रत्ययः वर्तते खलु अदिति इत्यत्र, तस्य आदौ स्त्री प्रत्ययान्तत्वं सम्पाद्यते। नाम अदिति इति शब्दस्य स्त्री प्रत्ययान्तत्वं सम्पाद्यते। क्तिच् कृतौ च संज्ञायाम् इति यः प्रत्ययः उक्तः क्तिच् इति, सः संज्ञायाम् उक्तः, नाम स्त्रियां नास्ति सः प्रत्ययः, स्त्री प्रत्ययेषु तस्य परिगणनं नास्ति।
एवं खलु? यतः सः शब्दः स्त्रीलिङ्गे अपि भवितुमर्हति, पुल्लिङ्गे अपि भवितुमर्हति। स्त्रीप्रत्ययविशेषः नास्ति, कः क्तिच् इति। अतः अदितिशब्दात् यदि स्त्रीभ्यो ढक् इत्यनेन अपत्यार्थकः ढक् प्रत्ययः करणीयः आदितेय इति शब्दस्य साधनाय, तर्हि अदिति इति शब्दस्य स्त्रीप्रत्ययान्तत्वं सम्पाद्यम्। तदर्थं किं क्रियते? कृदिकारादक्तिनः इति एकं गणसूत्रं वर्तते। स्त्रीप्रत्ययेषु इदं गणसूत्रं पठ्यते। अनेन सूत्रेण कृत् प्रत्ययान्तात् ङीष् प्रत्ययः विकल्पेन क्रियते। अतः प्रकृते अदिति इति शब्दात् कृदिकारादक्तिनः इत्यनेन सूत्रेण ङीष् इति प्रत्ययः क्रियते। ङीषः इ इति अवशिष्यते। सम्यक्। तर्हि अदिति इ इति जायते। अदिति इ इत्यवस्थायां यस्येति चैत्यनेन सूत्रेण अदिति इत्यत्र इकारस्य लोपः भवति। अदिति इति ईकारान्तः, दीर्घ ईकारान्तः एषः शब्दः सिद्धः भवति। अधुना अदिति इति शब्दः स्त्रीप्रत्ययान्तः सम्पन्नः। यदा स्त्रीप्रत्ययान्तः सम्पन्नः तदा अधुना अत्र स्त्रीभ्यो ढक् इत्यनेन अपत्यार्थकः ढक् इति प्रत्ययः भवितुम् अर्हति। अतः अदिति इति शब्दात् ढक्, ढकः अवशिष्टः ढ। ततः भवद्भिः व्याकरणे एकं सूत्रं श्रुतं स्यात्, आयने यीनि यः फडखजघां प्रत्ययादीनां। तेन सूत्रेण ढ, ककारस्य तु इति संज्ञा भवति, परन्तु यः अस्ति ढ इत्यत्र व्यञ्जनांशः यः अस्ति ढ इति, तस्य ढ एतस्य स्थाने एय इति आदेशः भवति। अतः अदिति एया, डकारोत्तरवर्ति अकारः तु तथैव तिष्ठति। पुनः एकं सूत्रं भवति किति च। किति च अनेन सूत्रेण आदिवृद्धिः भवति, अर्थात् अस्थाने आ इति आदेशः क्रियते। अतः आदिति आदिति आदितेय, आदिति एय इति भवति, परन्तु यस्येति चैतन्येन पुनः ति इत्यत्र तकारोत्तरवर्ती यः ईकारः अस्ति तस्यापि लोपः भवति। अतः आदित एय, आदितेय। ततः प्रथमा विभक्तेः बहुवचने आदितेयः इति प्रयोगः सिद्धः भवति इति अस्ति अत्र विशेषः। समीचीनम्। अग्रिमं शब्दम् अधुना पश्यामः। अग्रिमः शब्दः कः? दिविषदः। अत्र पश्यतु, एषः शब्दः दिविषदः। तर्हि दिविषद् इति यः मूलशब्दः अत्र, सः कथं देवपर्यायवाचकः भवितुम् अर्हति इत्येतस्मिन् विषये अत्र विचारः क्रियते। पश्यन्तु व्याख्यातारम्। दिवि सीदन्ति, सीदन्ति एतस्य कः अर्थः? वर्तन्ते। नाम दिवलोके, दिवलोके एतेषां येषां गतिः भवति इति भावः। तत्र षद् धातुः यः अस्ति सः एवं रीत्या भवति, षद्लु। षद्लु विशरणगत्यवसादनेषु। विशरणार्थः, गत्यर्थः, अवसादनार्थः, बहवः अर्थाः सन्ति, परन्तु अत्र तु अस्माभिः अपेक्षितः युक्त्यर्थः एव ग्राह्यः। धात्वादेः शः सः इत्यनेन षकारस्य सकारादेशः भवति, ल एतस्य इत संज्ञा भवति, उपदेशे जननासिक इति इत्यनेन सद् इति अवशिष्यते। दिवि इति सप्तम्यन्तम् अस्ति विग्रहे, पश्यन्तु। तर्हि दिवि सद् नाम दिवि इति सप्तम्यन्ते उपपदे सद् धातोः अर्थात् षद्लु विशरणेत्यादि धातोः इत्याद्यर्थकात् धातोः सत्सु दुष सत्सु दुष दुह दुह जिनी राजामुपसर्गेऽपि क्विप् इति एकं सुदीर्घं सूत्रं पाणिनीयशास्त्रे, तेन सूत्रेण क्विप् इति प्रत्ययः भवति। समीचीनं। का स्थितिः जायते? दिवि सद् क्विप्, क्विपः सर्वलोपः भवति इति वयं जानीमः। पकारस्य हलन्त्यम् इत्यनेन, ककारस्य लशक्वतद्धिते इत्यनेन इकारः उच्चारणार्थः अवशिष्यते, वकारः सः तु तस्य तु वेरप्रकृतस्य इत्यनेन लोपः भवति। अतः का स्थितिः अवशिष्टा? दिव दिवि सद्। समीचीनम्। इदानीम् अत्र सुपो धातु प्रातिपदिकयोः इत्यनेन
दिवि इत्यत्र या सप्तमी अस्ति ङि ङि दिव ङि दिव ङि ङि प्रत्ययं मेलयित्वा खलु दिवि इति जातम् तस्याः सप्तम्याः सुपोधातु प्रातिपदिकयोः इत्यनेन सूत्रेण लुक् प्राप्तः भवति नाम लोपविशेषः प्राप्तः भवति तथा चेत् दिविसद् इति नाम दिविषद् इति शब्दे वि वकारोत्तरवर्ति इकारः नैव श्रूयेत अतः किं करणीयं तदर्थम् अनुशासनम् अस्ति एकं वार्तिकम् अस्ति अलुक् प्रकरणे हृद्युद्भ्यां च इति अनेन वार्तिकेन ङेः अलुक् भवति नाम ङि प्रत्ययः अत्र लुप्तः भवति क्षन्तव्य तस्य अलुक् न लुक् अलुक् लुक् न भवति इति भावः नाम सः ङि प्रत्ययः अथवा सा सप्तमी विभक्ति तथैव तिष्ठति तर्हि दिवि इत्यत्र वकारोत्तरवर्ति इकारः तथैव स्थितः दिवि सद् इदानीं शब्दः तु दिवि सद् नास्ति खलु दिवि षद् इति अस्ति खलु तदर्थं षत्वमपि करणीयं तदर्थमपि अनुशासनम् अस्ति पश्यन्तु सुषामादिषु च अनेन सूत्रेण सकारस्य षत्वं भवति नाम सद् इत्यत्र सकारः अस्ति तस्य षत्वं भवति अतः दिवि षद् इति रूपं सिद्धं भवति तत्र नाम प्रथमा विभक्तेः एकवचने रूपद्वयं भवति दिवि सत् दिवि सद् वावसाने इत्यनेन विकल्पेन चर्तुं कुर्मः चेत् दिवि सत् दिवि सद् द्विवचने दिविषदौ बहुवचने दिविषदः बहुवचने यद् रूपं सिद्धं भवति तदेव रूपम् अत्र लिखितम् अस्ति पश्यन्तु दिविषदः इति समीचीनम् एवं रीत्या अत्र तु सन्धिवशात् ओकारः श्रूयते दिविषद् जस् लेखाः दिविषदस् लेखाः सस्य रुत्वं रु एतस्य उत्वं हसि च तदनन्तरं गुणः भवति दिविषदो लेखाः तच्च भवन्तः जानीयुः अपि अस्तु अत्र कश्चन विचारः क्रियमाणः अस्ति केन भानुजी दीक्षितमहोदयेन सः कथयति पश्यन्तु तत्पुरुषे कृतिबहुलम् इत्यत्र बहुलग्रहणसामर्थ्यात् व्याकरणशास्त्रं यदि किञ्चित् भवन्तः पठितवन्तः स्युः तत्र आधारभूतम् अपि पठितं स्यात् बेसिक् अपि किञ्चित् किञ्चित् तत्र बहुलं किं भवति इति यदि पठितं स्यात् तर्हि तत्र व्याकरणशास्त्रे एका कारिका आगच्छति क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचित् विभाषा क्वचिदन्यदेव विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति नाम बहुलं तादृशं वज्रम अथवा तादृशी काचित् शक्तिः भवति सूत्रस्य सविधे यत्र यस्मिन् सूत्रे बहुलं गृहीतं भवति तद् बहुलं किमपि कारयति यत् यत् तस्य इच्छा भवति तत् कारयति इच्छा तु लक्ष्यानुरोधेनैव भवति नाम लक्ष्यसिद्धिः यथा अपेक्षिता तथा कारयति बहुलम् इति सूत्रं यदि अन्यैः सूत्रैः सिद्धिः नापि जायमाना भवति कथयति इति ङेर् लुकि नाम अनेन सूत्रेण ङेः लुक् यदा भवति तदा द्युसद् इति रूपमपि भवति इति भावः तर्हि दिव सद् द्युसदः इत्यपि भवति समान एव अर्थे देवार्थे तर्हि ङेः लुक् जातः तस्मिन् पक्षे दिव सद् दिव उत् इत्यनेन वकारस्य स्थाने उकारः भवति दि उ सद् यण् भवति द्युसद् द्युसद् द्युसदौ द्युसदः एवमपि रूपाणि भवन्ति तदपि भवति इति एषः कथयति यद्यपि अमरकोशकारेण अत्र द्युसद् शब्दस्य पाठः न कृतः अस्ति देवतार्थे वस्तुतः देवतार्थे अत्र पाठः न कृतः तर्हि अन्यत्रापि कृतः स्याद् वा इति द्रष्टव्यं सद्यः अत्र एकः विचारः भवतु तर्हि कथमिदं वदति एषः भानुजीदीक्षितमहोदयः इति चेत् केनचन कविना देवतार्थे द्युसद् प्रयोगः कृतः अस्ति सः कः अतिप्रसिद्धः माघः कथं मनस्सु येन द्युसदान्यधीयत इति माघकाव्यस्य अत्र उदाहरणं प्रस्तौति तेन अत्र द्युसदां द्युसद शब्दस्य षष्ठीविभक्तेः बहुवचनं प्रयुक्तं वर्तते अतः एतादृशं तत्र अनुसन्धानात्मकं कार्यमपि भानुजीदीक्षितमहोदयः कृतवान् अस्ति इति अस्य टीकायाः महत्त्वं भवति एतादृशानि कार्याणि यद्यपि वयं पश्यामः तर्हि महाकाव्यानां विशिष्य पञ्चानां महाकाव्यानां प्रसिद्धः कश्चन व्याख्याता
बभूव श्रीमान् मल्लिनाथः। मल्लिनाथवर्यः महान् वैयाकरणः, विद्याजात्या सह वैयाकरणः, परन्तु सर्वशास्त्रपण्डितः आसीत्। सः एतादृशीः अत्यन्तम् उपयोगिनीः व्याख्याः महाकाव्यानि आदाय रचितवान्। अतः तथा रीत्या एषः अपि तत् नाम समन्वयनम् अनुसन्धानं च कुर्वन् लक्ष्यते भानुजीदीक्षितमहोदयः। अस्तु, भवतु नाम। अग्रिमं शब्दं पश्यामः मान्यः। अग्रे अस्ति, अत्र पश्यन्तु, लेखाः। लेखशब्दः अपि देवतार्थे प्रयुज्यते किं? सत्यं, प्रयुज्यते, वाङ्मये प्रयुज्यते। कथं तर्हि तत्र व्युत्पत्तिः? चित्रादौ लिख्यन्ते, नाम चित्रादौ येषां लेखः उल्लेखो वा क्रियते, तादृशाः एते देवाः भवन्ति। लिख अक्षरविन्यासे ये वदन्ति खलु यत् भारतीयपद्धतौ तु लेखनं नासीतेव, एते तु निरक्षराः, नाम वाचा उक्त्वैव विद्याः चालितवन्तः, लेखनं तु एते न जानन्ति स्म। ते पाणिनेः एतं धातुं पश्येयुः, लेखशब्दमपि पश्येयुः। लिख अक्षरविन्यासे, अक्षरशब्दमपि पठेयुः। अक्षरस्य विन्यासीकरणार्थे नाम लेखनार्थे एषः धातुः भवति। अतः वस्तुतः सत्यं तु इदमेव, समग्रे अपि जगति विद्या कासाञ्चिदपि विद्यानां, न केवलम् अध्यात्मविद्यानामेव, सर्वासामपि विद्यानां प्रादुर्भावः यदि कुतश्चित् जातः, तर्हि सः प्रादुर्भावः अस्य जगतः पूर्वभागे, अस्याः पृथिव्याः पूर्वभागे एव जातः। प्राच्याः वयं, भारतीयाः वयं, सर्वविद्यायाः प्रणेतारः वयम्। अस्तु, हाँ, तर्हि लिख इति धातोः अकर्तरि च कारके संज्ञायाम् इत्यनेन घञ् इति प्रत्ययः भवति अनेन सूत्रेण। सम्यक्, अकर्तरि कारके अपि घञ् प्रत्ययः भवितुम् अर्हति। नाम कर्तृभिन्नार्थे, तर्हि कर्मार्थे अत्र घञ् प्रत्ययः वक्तव्यः वस्तुतः। ये लिख्यन्ते अन्यैः, कुत्र? चित्रादिषु येषाम् उल्लेखः क्रियते इति, ते देवाः भवन्ति। लिख इति धातोः घञ् प्रत्ययो भवति। घञ् प्रत्ययस्य तु अकारः अवशिष्यते। ञकारस्य इति संज्ञा भवति, घकारस्य इति संज्ञा भवति, अकारः अवशिष्यते। तर्हि लिख अ उगन्तलघुपदस्य चैतन्येन लघुपदगुणः भवति। अतः लेख अलेख इति रूपं सिद्धं भवति। बहुवचने रामशब्दवत् रूपाणि भवन्ति, बहुवचने लेखाः इति रूपं सिद्धं भवति। अन्यः अपि अत्र व्युत्पत्तिप्रकारः कश्चन सूचितो वर्तते। ग्रीवाहस्तपादेषु तिस्रो लेखाः सन्ति येषां ते, नाम ग्रीवायां तिस्रः रेखाः, लेखाः नाम लेखा इत्यनेन रेखा विशेषः अपि गृहीतुं शक्यः। हस्ते अपि तिस्रः रेखाः, पादेषु अपि तिस्रः रेखा वा लेखा वा भवन्ति। श्रूयते, वयं तु प्रत्यक्षद्रष्टारः न स्मः। भगवतः श्रीरामचन्द्रस्य एवं पादे, ग्रीवायां च हस्ते च तिस्रः लेखाः आसन्, अथवा रेखा विन्यासविशेषः आसीत्, नाम ते दिव्याः भवन्ति इति भावः। अतः देवाः अपि तादृशाः भवन्ति। यद्यपि स्यात् तत्र किमपि विशेषः स्यात्, तत्तु द्रष्टव्यं, परन्तु वस्तुतः यद्यपि ज्योतिषिकानां फलकथयितॄणां सविधे हस्तरेखाशास्त्रमपि एकं भवति, तदनुगुणमपि ते बहु किमपि वदन्ति, कथयन्ति। परन्तु वयं यदि भगवतः श्रीकृष्णस्य पन्थानम् आश्रयेम, भगवतः रामस्य वा पन्थानम् आश्रयेम, तर्हि कर्म विना कापि सिद्धिर्न भवति। मम शरीरे एषा रेखा, सा रेखा, जातके तद् एतत् इत्यादि अपेक्षया, एतदहं न, स्वयं दैवज्ञः अपि वदन्ति, भोः जातकं दर्शितं सर्वं सम्यक् कृतं, परन्तु तदुत्तरं तु प्रारब्धस्य कर्मणः अथवा पूर्वजन्मार्जितकर्मणः यत् फलं, तस्मात् मुक्तिः सुतरां न लप्स्यते, तत्तु सुकर्माणि कृत्वैव लप्स्यते इति। भवतु न, तर्हि प्रकृतम् आगच्छामः। आम्, तर्हि एवं रीत्या अत्र किं भवति नाम तिस्रः लेखाः सन्ति येषां, तर्हि लेखशब्दः सिद्धः यदा, तर्हि लेखशब्दात्
लेखशब्दः पूर्वदपि साधयितुं शक्यते, यथा लेख इति शब्दः साधितः। लेखशब्दात् मतुबर्थे अच् प्रत्ययः अपि कर्तुं शक्यते। नाम लेखः अस्य अस्ति अथवा लेखः अस्मिन् अस्ति इति लेखः। अर्ष आदिभ्यो च इति एकं सूत्रमेव अस्ति। मतुपः अर्थः भवति तदस्यास्त्यस्मिन् इति मतुपस् प्रत्ययस्य अर्थः भवति। तत् अस्य अस्ति तत् अस्मिन् अस्ति, अतः तस्मिन् अर्थे अच् इति प्रत्ययः भवति इति। अतः लेखशब्दः सिद्धः भवति। लेखो लेख्ये सुरा सुरे लेखा लिपिराजिकयोर्मता इति कस्यचित् ग्रन्थस्य अत्र इति न उदाहरणं दत्तमस्ति। अस्यैव ग्रन्थस्य वा अन्यस्य ग्रन्थस्य वा इति तु द्रष्टव्यम्। अहं न जानामि अस्याः पङ्क्तेः विषये। अस्तु, अग्रे गच्छामि। अग्रिमं शब्दं पश्यन्तु मान्यः, अदितिनन्दनाः इति अस्ति। सम्यक्, अत्र क्लेशः एव नास्ति। सामान्यतया विग्रहम् उक्त्वा अग्रे गतवान् एषः। पश्यन्तु, अदितेः नन्दनाः, अदितिनन्दनाः तावदेव। षष्ठी तत्पुरुषसमासो भवति। अदितिशब्दः अधुनैव अस्माभिः व्युत्पादितः, तद्विषये अधुनैव दृष्टम्। नन्दनाः नाम पुत्राः। न? तत्र नन्दिग्रहितचादिभ्यो ल्युणिन्यचः इति सूत्रे नन्दधातुः यः पठितः णिजन्तः, तस्मात् णिजन्तधातोः ल्युप् प्रत्यये सति नन्दनशब्दः सिद्धः भवति। नन्दणिच् ल्यु ल्यु एतस्य यु अवशिष्यते, तस्य अन आदेशः भवति। नन्द इ अन णेरिणिटि इत्यनेन णिचः लोपः भवति। नन्दयति इति नन्दनः इति व्युत्पत्तिः खलु। नाम आनन्दयति यः सः नन्दनः भवति, नाम सः पुत्रः भवति इति। सम्यक्। इदानीं केचन पुत्राः तु भवन्ति, ते आजीवनम् आनन्दं जनयन्ति, परन्तु केचन पुत्राः भवन्ति, ते बाल्ये एव आनन्दं जनयति। नाम मम बालः अस्ति, पुत्रः अस्ति, द्रष्टुम् उत्तमः अस्ति, अतः नन्दयति नाम आनन्दं जनयति। आजीवनं जनयन्ति इति केनापि न दृष्टं, तत्तु पश्चात् सन्ततिः कथं भवति इति वक्तुं न शक्यते, परन्तु कदाचित् वा जीवने, तस्य जन्मसमये वा तस्य शैशवे वा बाल्ये वा पुत्रः कथञ्चित् नन्दयति एव। अपि च पुत्रशब्देन केवलं पुमान् अपत्यमेव न गृह्यते, स्त्री अपत्यमपि गृह्यते। अपत्यार्थवाचकः अपि पुत्रशब्दः भवति। सम्यक्। अस्तु, तर्हि अदितेः नन्दनाः ये भवन्ति, पुत्राः ये भवन्ति, ते अदितिनन्दनाः इति अपि देवशब्दपर्यायेषु गृहीतं वर्तते। सम्यक्। आदित्या, अग्रिमश्लोके आदित्य इति शब्दः अस्ति। एतस्य व्युत्पत्तिः कथम् इति चेत् पश्यन्तु। हा, अदितेः अपत्यानि, अदिति इति शब्दः पूर्वं साधितः खलु मान्यः। ततः अदितेः अपत्यानि इत्यर्थे कश्चन तद्धितप्रत्ययः भवति। सः तद्धितप्रत्ययः केन सूत्रेण भवति इति चेत् दित्यदित्यादित्यपत्युत्तरपदान्यः इति तद्धितेषु किञ्चन सूत्रं पठ्यते। तत्र केचन शब्दाः परिगणिताः सन्ति। तेभ्यः शब्देभ्यः ण्यप्रत्ययः तत्र प्राग्दीव्यतीयेषु अर्थेषु उक्तः यः अपत्यार्थः, तस्मिन् अपत्यार्थे अपि भवति इति विस्तरेण जानीमः वयं यदा पाणिनीयं व्याकरणं पठामः। अत्र तु भवन्तः सामान्यतया अदिति इति शब्दात् ण्यप्रत्ययः अस्ति, तस्य य अवशिष्यते। चुरु इत्यनेन ण एतस्य इति संज्ञा भवति। अदितीय इति स्थिते तद्धितेषु चामादे इत्यनेन आदिवृद्धिर्जायते। अस्थाने आ भवति। आदितीय यस्य इति चैत्यनेन तकारोत्तरवर्जिनः इकारस्य लोपो भवति। आदित्य आदित्य विभक्तिकार्ये कृते, नाम सुप्रत्ययः तस्य ऋत्वविसर्गादिके कृते आदित्यः इति प्रयोगः एकवचने सिद्धो भवति। आदित्याः इति च बहुवचने प्रयोगः सिद्धः भवति इति भावः। सम्यक्। अग्रिमां पङ्क्तिं त्यजन्नस्मि, यतः अत्र परिभाषाणां नित्यानित्यत्वविचारः अस्ति, किञ्चित् व्याकरणे अगाधतया प्रवेष्टव्यं भवति, अतः। अस्तु, जिज्ञासा भविष्यति चेत् प्रश्नानुरोधेन कर्तुं शक्यते, चिन्ता नास्ति। सद्यः अग्रिमशब्दं प्रति गच्छामि। ऋभवः, यतः मया भवत्सु अत्र अतिसामान्यं व्याकरणं सिद्धान्तरहितम् उच्यमानम् अस्ति। प्रक्रिया केवलं तावदेव, किञ्चित् विग्रह प्रक्रिया तावदेव। सिद्धान्तव्याकरणे यदि प्रवेष्टव्यं भवति, तत्र तु समुद्रवत् विचाराः भवन्ति। अन्तः अगाधरूपेण प्रविश्य विचाराः करणीयाः भवन्ति, तावत् न वदन्नस्मि। अस्तु, ऋभवः इति अस्ति। तर्हि पश्यन्तु अन्यः अत्र आगच्छन्तु। ऋभुशब्दः अत्र साधनीयः, तदा एव
ऋभव इति सेत्स्यति। हा, हा, पश्यन्तु, ऋशब्दवाच्यः स्वर्गः। स्वर्गाः बहुविधाः भवन्ति, तत्र कश्चन स्वर्गः अस्ति, तस्य नाम एव ऋ इत्येव अस्ति, तावदेव। तद् कथं कुत्र अस्ति तदर्थं वाङ्मयं द्रष्टव्यं स्यात्, अहं न जानामि। तथापि अहं तु व्याख्यातारं पठित्वा वदन्नस्मि। नाम कश्चन स्वर्गः स्यात्, तस्य स्वर्गस्य ऋ इति नाम अस्ति। कदाचित् एषः स्वर्गः गरुडपुराणे स्यात्, कस्मिंश्चित् पुराणे स्यात्, अथवा ब्राह्मणारण्यकादिग्रन्थेषु अपि चर्चितः स्यात्। मया तावत् अनुसन्धानं न कृतम्। आगच्छन्तु, अङ्गीकुर्मः। सद्यः व्याख्याता कथयति, चिन्तयामः। नाम एकः स्वर्गः अस्ति, तस्य स्वर्गस्य नाम ऋ इति अस्ति। ऋशब्दवाच्यः कश्चन स्वर्गः अस्ति, तस्य स्वर्गस्य नाम ऋ इति अस्ति। अदितिर्वा, नाम ऋशब्दः अदित्यर्थे अपि प्रयुज्यते इत्यपि अस्ति। अतः द्रष्टव्यः एकवारं कोशः। ऋशब्दस्यापि बहवः अर्थाः भवितुम् अर्हन्ति। एकवर्णानामपि, नाम एकाल्भूतानां वर्णानामपि अर्थाः भवन्ति खलु। नाम वर्ण अथवा एकाल्भूतानां शब्दानामपि अर्थः भवति खलु। यथा अ इति विष्णुः भवति, इ इति अग्निः भवति, एवं रीत्या अस्ति। ऋ इति शब्दस्यापि बहवः अर्थाः सन्ति। स्वर्गः इत्यपि अस्ति, अदितिः इत्यपि अर्थः अस्ति। सम्यक्। ऋ इति अव्ययमपि अस्ति मान्यः। स्वरादिनिपातमव्ययम् इति स्वरादिगणे पठितं किञ्चन अव्ययम् इदं भवति। किम्? ऋ इति। सम्यक्। अत एव कथयति स्वरादिपाठात् अस्य अव्ययत्वं भवति। अस्य अव्ययस्य च स्वर्गः, अदितिः इत्यादयः अर्थाः सन्ति। अव्ययकोशोऽपि द्रष्टुं शक्यते अर्थविस्तरेण, तत्र ज्ञानार्थम्। तत्र तत्र नाम ऋ इत्याख्ये स्वर्गे, ततो वा, नाम ऋ इत्याख्यात् स्वर्गात् अथवा अदितिवाचकः यः ऋ शब्दः, तस्याः सकाशात् वा भवन्ति, नाम जायन्ते इति अर्थे ऋ इति उपपदे सति भूधातोः, भवन्ति इत्युक्तं खलु अत्र पश्यतु, भू भवन्ति, भूधातुः अस्ति अत्र। ऋ भू इति अस्मात् धातु ऋ इति उपपदे, ऋ इति उपपदे भूधातोः एकं सूत्रमस्ति, मितद्वादित्वा डुः। नाम तत्र मितद्वादिगणे वार्तिकमेकं पठितं, तेन अत्र डु प्रत्ययः भवति। डु इति प्रत्ययः भवति। सम्यक्। डु इति अत्र एषः ड इति, डबल् ड इति मा अत्र शङ्कन्ताम्। अत्र डु इति अस्ति। सम्यक्। दकारस्य इतसंज्ञा भवति, उ इति अवशिष्यते। ततः ऋ भू डु, डु एतस्य उकारस्य इतसंज्ञा जाता, क्षन्तव्यः, डकारस्य इतसंज्ञा जाता। ऋ भू उ इति जाता स्थितिः। तदनन्तरं टेः इत्यनेन सूत्रेण तत्र भू इत्यत्र ऊकारस्य लोपः भवति, टिभूतः उकारः यः। त्रिका स्थितिः जायते, ऋभ उ, ऋभु इति जायते। सम्यक्। ततः ऋभु इति शब्दस्य एव इमानि रूपाणि भवन्ति। ऋभुः, ऋभु, ऋभवः। सम्यक्। इति तत्र केचन प्रतिपादयन्ति। केचन तु ऊकारान्तं शब्दमपि स्वीकुर्वन्ति। ते अत्र ऋ उपपदस्य क्विप् इति शब्दमपि स्वीकुर्वन्ति। ते अमरकोशे अपि पाठमेव स्वीकुर्वन्ति। ऋभुवः इति अस्ति, ऋभवः इति न, ऋभुवः इति अस्ति। तथा चेत् अत्र क्विप् प्रत्ययः यदि कृतः तर्हि कथं स्यात्? तर्हि अत्र ऋ भू क्विप्, क्विपः सर्वलोपः, कृदन्तत्वात् प्रातिपदिकसंज्ञा। ऋभु इति शब्दः सेत्स्यति, ऋभुः, ऋभुवौ, ऋभुवः, एवं रूपाणि भविष्यन्ति। यथा भूः, भुवौ, भुवः इति भवन्ति। इत्यपि अन्ये इति केचन तथा पाठं स्वीकृत्य व्युत्पादयन्ति इति अत्र उच्यते। सम्यक्। मान्यः एवमेव अग्रिमः शब्दः अस्ति अस्वप्नः। एतम् एकं शब्दं स्वीकृत्य वयम् अग्रे गच्छामः, नाम अद्यतनपाठम् उपसंहरिष्यामः। अविद्यमानः स्वप्नः येषां, पश्यन्तु, नाम येषां स्वप्नः भवति निद्रा। सम्यक्। अत्र ञिष्वप् इति धातुः भवति। स्वप्न इत्यत्रापि कः धातुः? ञिष्वप्। तस्य किम् अवशिष्यते? स्वप्। तर्हि पाणिनीयम् एकं सूत्रं स्वपो नन्, तेन सूत्रेण अत्र स्वप् धातोः नन् प्रत्ययः क्रियते।
भावे स्वप्न स्वप्न नाम निद्रा इत्यर्थः निद्रा क्रिया इत्यर्थः भावः नाम क्रिया तर्हि अविद्यमानः स्वप्नः नाम येषां निद्रा एव न भवति यैः नेत्रं निमीलितं चेदपि सा तेषां निद्रा न भवति सा योगनिद्रा भवति नाम ध्यानावस्था एव भवति अतएव कश्चन योगी यदा अ, योगस्य सिद्ध्युपलब्धीनां पराकाष्ठां सम्प्राप्य साक्षात्कार स्थित्युन्मुखः जायते तदा तस्मिन् योगिनी लौकिकी निद्रा न भवति पारमार्थिकी योगनिद्रा एव भवति यतः सः आहार जलादिना रहितः केवलम् क्षणे तु सः योगी वायुसेवनेनैव स्वकीयं जीवनं चालयितुं शक्नोति इति तादृशाः सन्ति अधुनापि परन्तु विरलाः भवन्ति शतकोटिजनेषु कश्चन द्वितरः एव स्युः तादृशाः अस्तु तर्हि तादृशाः वस्तुतः देवा एव भवन्ति अपि च एते सर्वेपि तादृशाः अधुनापि यदि सन्ति तर्हि ते देवपदवाच्याः एव ते अस्वप्नाः इत्येव हाँ कदाचित् 24 अवर्स् पर्यन्तं निद्रां न कृत्वा अपि वयम् अस्वप्नाः भवितुम् अर्हामः परन्तु सा निद्रा लौकिकी निद्रा भवति तदनन्तरम् अस्माभिः शयनं करणीयमेव भवति अन्यथा मरणमेव भवति अतः निद्रा एकम् औषधं भवति इति मान्याः अहम् अत्रैव अद्यतनपाठस्य उपसंहृतिं कुर्वन् अस्मि श्लोकः सम्पन्नतां न गतः चिन्ता नास्ति इतः अमर्त्या इतः अग्रे वयम् अग्रिमपाठे पठिष्यामः अधुना भवतां यदि कोऽपि प्रश्नः तर्हि कृपया उपस्थाप्यताम् अन्यथा मङ्गलमुखेन वयम् अद्यतनपाठस्य अत्र सम्पन्नतां कुर्मः नमस्कारः महोदय आम् तत्र आदितेयाः अपि च अदितिनन्दनाः इति समानार्थकौ किल तत्र तु सत्यं सत्यं तथापि अदितेः एतादृशसन्दर्भे अहं किं पश्यामि पश्यन्तु यद्यपि अदितिनन्दनः इति अर्थः तद्धितशक्त्यापि लभ्यते यथा अदितेः अपत्यानि आदित्याः न वा सत्यं क्वचित् इदानीम् अदितिनन्दन इति शब्दः यद्यपि वाङ्मये प्रयुक्तः स्यादेव क्लेशो नास्ति गतपाठेपि एतादृशी चर्चा जाता आसीत् सत्यं महोदय क्वचित् कोशकारस्य श्लोकनिर्माणम् अपि एका मर्यादा भवति यदि स श्लोकरूपेण शब्दान् लिखन् अस्ति दिविशदो लेखा इत्यत्र आगत्य स चिन्तितवान् कथं पादपूर्तिः क्रियेत अतः सः एकं शब्दं कल्पितवान् अपि स्यात् अस्तु तस्याञ्च कल्पनायां दोषः अपि न स्यात् यथा गते पाठे एव मया किम् उक्तमासीत् कैश्चित् पृष्टं लक्ष्मीमहोदया वा काचित् पृष्टवती यत् महोदय एतावन्तः एव सन्ति परन्तु एकः शब्दः देवतार्थे इतोपि श्रूयते खलु सः तु अत्र नास्ति तथा न निर्मातुं तु अहम् अधुनैव अत्र उपविश्य 100 इतोपि शब्दान् निर्मास्यामि देवतार्थे कुत्रचित् समासं कुत्रचित् विग्रहं कृत्वा कुत्रचित् स्तद्धितप्रत्ययं योजयित्वा किमपि कृत्वा भविष्यन्ति अन्येपि शब्दाः परन्तु तेषु अपि प्रसिद्धः व्यवहारः अतिप्रसिद्धः शब्दः वाङ्मये देवार्थे रूढः ते तु अत्र परिगणिताः एव किञ्च क्वचित् श्लोकनिर्माणमर्यादया अपि तेन तादृशः शब्दः अत्र अदितेः नन्दनः अदितिनन्दनः इत्यपि पठितं स्यात् अतः नाम एते एव एतावन्त एव इति नास्ति इतोपि अधिकाः भवितुमर्हन्ति वयं निर्मातुं शक्नुमः परन्तु एतदपि कारणं यत् मया उक्तम् एकम् अपि च वस्तुतः सः नाम प्रसिद्धान् शब्दान् दृष्ट्वा अत्र अन्तर्भावितवान् इत्यपि तत्र भवितुमर्हति उभयतः समन्वयनम् अस्माभिः कर्तुं शक्यते महोदय द्वितीयप्रश्नः अपि अस्ति तत्र दिविशदः इति अस्ति किल शद्रु धातुतः अस्ति परन्तु अस्य समासस्य अर्थः किमस्ति महोदय दिवि सीदति नाम दिवि वर्तन्ते इति उक्तवान् खलु अत्र पश्यन्तु दिवि सीदन्ति शद्रु धातु तु तत्र विशरण
पर्त्यवसानादेषु इति अर्थे अस्ति तत्र परन्तु तत् गतिरपि अस्ति खलु, वर्तनमपि एका गतिरेव। ओ एवम् अस्तु ओ अपि च गति अन्ततः अस्तु अन्ततः वस्तुतः धातूनां निर्देशः तु आधुनिकः, सत्यं भूसत्तायाम् इत्येव न। यागात् स्वर्गो भवति इत्यादिषु भूधातु उत्पत्त्यर्थकः अपि अस्ति। यागात् स्वर्गः भवति, नाम यागकरणेन स्वर्गस्य उत्पत्तिः भवति, तत्र उत्पत्त्यर्थः अस्ति इति सर्वं चर्च्यते। तत्र कौमुदी कक्षायां, नाम कौमुद्यां तिङन्तप्रकरणे एतत् सर्वं विस्तरेण चर्च्यते। भूसत्तायाम् एतवृद्धौ इति धातूनाम् अर्थनिर्देशः सूत्रकारेण न कृतः वर्तते। पश्चात् कश्चन विद्वान् जातः, तस्य नाम भीमसेनः इति आसीत्। भीमसेन धारवाड़ कर्नाटक वाले नहीं, अन्यः कश्चन, सः धातूनां निर्देशं कृतवान्। धातूनाम् अनेकार्थत्वं भवति इति तु स्वयं पाणिनिना एव ज्ञापितं वर्तते। अतः विशरणादिषु यदि कोऽपि अर्थः अत्र सङ्गतः नापि भवति तर्हि अन्यः कोऽपि युक्तः अर्थः स्वीकर्तुं शक्यते, क्लेशः नास्ति। धातूनाम् अनेकार्थत्वात् इति अस्ति। परन्तु अत्र शक्यते एव, यथा गतिः अस्ति खलु, दिवि सीदन्ति, नाम दिवि द्युलोके गतिं कुर्वन्ति ये ते देवाः, एतादृशः अपि अर्थः भवितुम् अर्हति, क्लेशः नास्ति। अस्तु अपि च तत्र अस्वप्नाः इति उक्तं, स्वप्नाः इति नास्ति इति निद्रा नास्ति इति एव अवगन्तुं शक्नुमः किल सत्यं, महोदय? देवताः न निद्रान्ति, निद्रा तु अस्मादृशानाम् अदेवानां कृते भवति। अद्यत्वे तु सर्वेषाम् इंसोम्निया निद्रा एव नास्ति बहुषु अतः ते अतः ते अपि स्वप्नाः एव भवन्ति। अस्तु महोदय, उत्तमम् अस्ति, महोदय, धन्यवादः। द्युसदः इत्यस्य व्युत्पत्ति एकवारं पुनः वदति वा? तदेव, नाम दिवि सीदन्ति इत्येव व्युत्पत्तिः तत्र, परन्तु अस्य ङेः तत्र सप्तम्याः लुक् भवति, तत्पुरुषे कृतिबहुलं केषाञ्चन मते, तावदेव। तर्हि तत्र ऊकारः हा, दिव सम्प्रसार दिव सद् इति भवति, ततः एकं सूत्रमस्ति दिव उत्। दिव उत्, हा, अस्तु। तेन सूत्रेण वकारस्य उकारः भवति, दि उ यण् द्यु सद् द्युसद् द्युसदौ द्युसदः एवं भवति। स्पष्टम्? अजन्तप्रकरणे वयं पठितवन्तः। हा, शब्दः तु एषः हलन्तः द्युसद् इति। दिव अन्यत्र औ दिव अन्यत्र उत्। भवत्या पठितं स्यात्। हा, राधिका महोदय भवती हस्तमुन्नीतवती आसीत्। नमस्ते न, महोदय। महोदयः अस्ति वा? सोरि, राधिका हा, वल्लभ, क्षन्तव्य, मया समग्रं नाम न पठितं, राधिका वल्लभदास्ति, वदन्तु कृपया। हा, लेखा इत्युक्ते चित्रादौ लिख्यन्ते, आमाम्। चित्रादौ लिख्यन्ते इत्युक्ते किम्? नाम पश्यन्तु, आदौ वस्तुतः अत्र किं पश्यन्तु, अत्र चित्रादौ लिख्यन्ते ते लेखाः भवन्ति। हा, चित्रं नाम एकं तु यत्किमपि चित्रम् अस्माकं पुरतः, यथा एतद् वस्तुतः मया यद् भवतां पुरतः दर्शितम् अस्ति, इदमपि एकं चित्रमेव अस्ति। हम्म, हम्म। तत्र यथा वयं प्रसिद्धम् इतिहासपुस्तकम् उत्थाप्य पश्यामः, महाभारतं वा पश्यामः, रामायणं वा पश्यामः, तदा तत्र कथाः अक्षररूपेण अपि भवन्ति, मध्ये मध्ये चित्राणि अपि भवन्ति। यथा वसिष्ठः यज्ञं कुर्वन्नस्ति, कारयन्नस्ति, अथवा दशरथः यज्ञप्रसादं स्वीकृत्य पत्नीनां कृते यच्छन्नस्ति, पुत्रकामेष्टि यज्ञः प्रचलति। हा, तत्र देवानां तत्र लेखः, चित्रीकरणं कृतं भवति तथा रीत्या। अक्षरविन्यासः, यद्यपि अक्षरविन्यासः नाम वर्णलेखनम् इत्यपि, अक्षरविन्यासः इत्यस्य अन्यः अपि अर्थः भवितुम् अर्हति। नाम वर्णलेखनमेव अक्षरविन्यासः इति न, न क्षरतीति अक्षरं यः न नश्यति, हा, वस्तुतः तेषां नाशः न भवति। केषां देवानां, तेषां काचित् स्वरूपकल्पना, रूपकल्पना अस्माभिः कृता भवति, तेषां विन्यासः, नाम तत्र आकृतेः निर्माणं क्रियते, हम्म, येषां तादृशाः ते लेखाः इति। हम्म, अतः तादृशाः लेखाः रेखारूपेण अपि भवन्ति।
तदेव अग्रे उच्यते ग्रीवाहस्तपादेषु तिस्रः लेखाः सन्ति येषां हम्म, रेखात्रयम् एतत् पश्यन्तु अत्र पश्यन्तु हाँ, एकं द्वे त्रीणि एवं स्वाभाव्येन केषाञ्चन कण्ठे पादे ग्रीवायां च एवं रेखाः हाँ, भवन्ति ते हाँ, विलक्षणाः भवन्ति ते देवाः भवन्ति एवं हम्म, रीत्या अपि व्युत्पादनं क्रियमाणमस्ति हम्म, सम्यक् महोदय हाँ, सम्यक्। ऋभु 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 शब्दस्य व्युत्पत्तिः आम् ऋ इत्युक्ते अदिति अथवा स्वर्ग। स्वर्गः एवम् एवं आ, भू ततः तत्र ततः वा भवन्ति ये ते ऋभवः नाम स्वर्गे भवन्ति अथवा स्वर्गात् अथवा अदितेः सकाशात् वा भवन्ति ये हाँ, अदितेः सकाशात् जायन्ते ये ते हम्म, देवाः हाँ, धन्यवादः महोदय, हाँ, धन्यवादः। महोदय नमस्ते। महोदय नमो महोदय नमः अस्मिन् श्लोके यदि संक्षेपेण वदामः हम्म। तर्हि अत्र यः लिङ्गः सर्वत्र पुल्लिङ्गः अस्ति रूपभेदेन सहचारेण च ज्ञातुं ज्ञायते भगिनि महोदय। आम् आम् अत्र पश्यन्तु आरम्भात् तत्र कति शब्दाः आम् चतुर्विंशतिः ये शब्दाः भवन्ति खलु वृन्दारकपर्यन्तम् अत्र वृन्दारकपर्यन्तम् तत्तु महोदय सत्यम्। अमर इति आर आर आरभ्य आम् वृन्दा आर्क इति पर्यन्तं सर्वे पुल्लिङ्गे अस्ति। आम् आम् देवता देवतानि पुंसि वा इत्युक्ते न पुंसि पुंसि च आम् देवता इति स्त्रियाम्। आम् अतः अमर इति यः पुल्लिङ्गे अस्ति तेन सह वयं जानीमः महोदय। नो चेत् सर्वे एव पुल्लिङ्ग अस्ति अतः सर्वे सहचार्यात् अ, सत्य सर्वे पश्यन्तु एव ये तु अकारान्ताः अकारान्ताः सन्ति यथा अमराः निर्जराः त्रिदशा विबुधाः सुराः इत्यादयः तेषु तु क्लेशः एव नास्ति ते तु तेषां प्रसिद्धं रूपम् अस्ति पुल्लिङ्गे अतः तद् रूपमादाय पुल्लिङ्गता निर्णीयते इदानीं सुपर्वन् नकारान्तः अस्ति सुमनस् सकारान्तः अस्ति सम्यक् आम् एतेषां तर्हि हलन्तत्वम् अस्ति अपि च दिवौकस् सकारान्तः अस्ति एतेषां हलन्तत्वम् अस्ति एतेषां कथं पुल्लिङ्गनिर्णयः क्रियते इति चेत् साहचर्यात् यतः सुपर्वन् शब्दात् पूर्वं श्लोकस्य पूर्वभागे अपि अकारान्तः पुल्लिङ्गे दृश्यन्ते सुमनस् सुपर्वन् सुमनस् एतदनन्तरं पुनः मध्ये अकारान्तः आगतः त्रिदिवेश इति पुनः दिवौकस् एतदनन्तरं पुनः अकारान्तः आगतः एवं रीत्या मध्ये अकारान्तः अपि सन्ति हलन्तः अपि सन्ति अतः अकारान्तानां साहचर्यवशात् एतेषां सर्वेषामपि पुल्लिङ्गता एव निर्णेतव्या महोदय अस्तु अस्तु महोदय गतवर्गे महोदय एक शब्द भवान् पाठितः महोदय त्रिदिशः। हाँ तत्र महोदय व्युत्पत्तिवेलायां हाँ भवान् उक्तवान् आसीत् त्रिदशा यः दीर्घ आकारान्त अस्ति सः यदि त्रिदश इति ह्रस्व आकारान्तं हाँ परिवर्तनं भवति हम्म। तत्र महोदय गौ स्त्रियाम् इति सूत्रेण भवति महोदय व्याख्यानेन तु भिन्न दत्तं महोदय। व्याख्याने किं दत्तं महोदय व्याख्यानेन महोदय अत्र पश्यतु अत्र सूत्रं भिन्नम् अस्ति महोदय बहुव्रीहिसङ्ख्याये। चार हाँ हाँ एकक्षणं न न द्विधा भवति व्युत्पत्तिः वदामि चार हाँ अत्र पश्यतु त्रिः दश वा अत्र पश्यन्तु एकं तु एकव्युत्पत्तिः तु एषा अस्ति तृतीया यौवनाख्या दशा येषां सम्यक् यत्र तु बहुव्रीहिः एवं स्वीक्रियते नाम तृतीया दशा वर्तते येषां तत्र तु दशाशब्दस्य आकारस्य ह्रस्वविधानं तदेव किं गोस्त्रियोरुपसर्जनस्य इति इत्यनेन महोदय किन्तु ये बहुव्रीहि समास भवति तत्र महोदय संख्या 2 to 25 इत्यनेन न नव महोदय। न न पश्यन्तु यदा अस्माभिः एवं विग्रहः स्वीकरणीयः खलु तृतीया दशा येषां तदा दशा इति शब्दः संख्यावाचकः नास्ति दशा इति दशा आकारान्तः शब्दः रमाशब्दवत् दशा दशे दशाः अवस्थावाचकः अस्ति
अस्तु महोदय। यदा तु त्रिः दश एतादृशी व्युत्पत्तिः स्वीक्रियते, त्रि उपपदे सति दशन् इति नकारान्तः संख्यावाचकः शब्दः स्वीकृतः, तत्र च संख्यया व्ययासन्नादूराधिकसंख्येयः इत्यनेन बहुव्रीहिः समासः स्वीकृतः, तदा तु त्रिदशन् इति शब्दात् बहुव्रीहौ संख्येये डज बहुगणात् अनेन सूत्रेण डच् इति प्रत्ययः भवति। तदा त्रिदशन् डच् इति अवस्थायां डचः अवशिष्यते, चकारस्य संज्ञा अकारस्यापि संज्ञा, त्रिदशन् इति अवस्थायां टेः इत्यनेन सूत्रेण दशन् इत्यत्र विद्यमानस्य अन् एतस्य लोपः भवति। किमवशिष्टं? त्रिदश त्रिदश, तदा त्रिदश शब्दः अनेन प्रकारेण साधनीयः। यथा प्रयोगः श्रुतः स्यात् भवता। अद्य एकं प्रयोगं वदामि। अद्य मम गृहे उपदशाः जनाः आगताः। कोऽर्थः? कि भैया आज मेरे घर में लगभग 8-9 लोग आ गए। दश इत्यस्य समीपे ये भवन्ति ते उपदशाः इत्युच्यन्ते। मतलब पूरे वो 10 भी नहीं होते, परंतु 8 या 9 लोग कुछ हम मेरे घर में आज आए हैं। तर्हि तादृशविवक्षायां तत्र बहुव्रीहि समासः भवति। अतः उप इति उपपदे सति दशन् शब्दात् तत्र संख्यया व्ययासन्नादूराधिकसंख्या संख्या इत्यनेन बहुव्रीहि, पुनः बहुव्रीहौ संख्येये बहु डज बहुगुणादित्यनेन समासान्तः डच् प्रत्ययः भवति। तादृश डच् प्रत्ययपरतः टेः इत्यनेन सूत्रेण दशन् इति संख्यावाचकस्य अन् इत्यस्य लोपः भवति। अतः सः एकः भिन्नः व्युत्पत्तिप्रकारः। मया तु गते पाठे एकः एव व्युत्पत्तिप्रकारः उक्तः, यस्मिन् व्युत्पत्तिप्रकारे मया दशा इति शब्दः आकारान्तः अवस्थावाचकः स्वीकृतः, यस्य च व्युत्पत्तिः भिन्नप्रकारेण भवति। दशति इति दशा, नाम आम् आम्, सर्पवत् तत्तु दशनम्। भवान् उक्तवान्। तत्र आम् आम्, आकारान्तः अवगतं अस्ति, महोदय। तस्य च ह्रस्वविधानं तु तेनैव पथा यथा मया उक्तं। यद् भवता उच्यमानम् अस्ति तत्तु मया गते पाठे नोक्तं। तत्र तु एवं रीत्या नाम दशन् इति भवति, तत्र दशन् इत्यत्र अन् इत्येतस्य लोपः भवति इति भेदः अस्ति। अस्तु अस्तु अस्तु, इत्युक्ते महोदय प्रकारद्वयं व्युत्पत्तिं आमाम्, ये ज्ञातुं शक्नुमः। प्रकारद्वयमेव न, इतोपि अधिकाः प्रकाराः भवितुम् अर्हन्ति। एवं खलु? अस्तु अत्र अस्तु पश्यन्तु, इतोपि वदति अग्रे, जन्म सत्ता विनाशाख्यास्तिस्रो दशा येषां वा त्रीन् तापान् दशन्ति। अत्र बहु किमपि अन्यविधः, तत् पुनः खण्डनमपि करोति, तन्न नाम अस्तु केनचन तथा उक्तं तथा न इति, परन्तु मया तु सामान्यतया उक्त्वा अग्रे गतं। तथापि उत्तमं, भवन्तः इतोपि अधीत्य प्रश्नान् कुर्वन्ति, तद् ममपि स्मारणाय भवति, अस्माकं सर्वेषां ज्ञानवर्धनाय च भवति। तावत्। महोदय, एकम् अन्य प्रश्नः अस्ति महोदय। सुपर्वान् इति शब्दस्य व्युत्पत्तिं वेलायां सुपर्वन्, महोदय एकं सु सुपर्वन् सुपर्वन्, शब्दः, सुपर्वान् सुपर्वन्। इत्युक्ते महोदय तत्र महोदय एक पंक्ति भवान् उक्तः, अङ्गुल्य आदिग्रन्थि, तस्य को अर्थः महोदय? तद् मया गतपर्याये, वस्तुतः अयं विषयः ममापि स्पष्टः नास्ति, तद् गतपर्याये अपि अहम् अत्र तथैव स्पष्टतया उक्तवान्, अपि अग्रेपि वदिष्यामि। पश्यन्तु, अहम् एतत् यद्यपि भवन्तः अतीव श्रद्धया आगताः सन्ति, परन्तु अहम् आत्मनः विषये वदामि। वस्तुतः अहं मूलतः वैयाकरणः, नाम मम विद्यावंशः व्याकरणं भवति, परन्तु अमरकोशस्य वैयाकरणैः सह सम्बन्धः भवति। यदा अमरकोशः स्वयमपि वैयाकरणः आसीत्, एषः यः ग्रन्थस्य व्याख्याता अस्ति, एषोऽपि वैयाकरणस्य एव पुत्रः वैयाकरणः एव। कः? भानुजीदीक्षितः। इदानीं सुष्ठुपर्व अमावास्यादिचरितं, नाम अमावास्यादिचरितं किमपि पर्व नाम उत्सवः अस्ति तेषां, तर्हि तत्र एषः परिगणयन् अस्ति अङ्गुल्यादिग्रन्थिः। एतत् तेषां पर्वणः नाम वा किं वा एतदर्थं किञ्चित् तत्र पुराणम् अथवा ऐतिह्यं देवतानां विशेषेण विवेचनं यस्मिन् ग्रन्थे स्यात् तादृशमेव द्रष्टव्यं भवति। अथवा अमरकोशे एव कदाचित् अग्रे आगच्छेत् वा इति तत्र वक्तुं न शक्यते। अथवा तत्र अङ्गुलिग्रन्थि, अङ्गुलिमुद्रा, अङ्गुलिमुद्रा, न अमरकोशे एतद् शब्दकल्पद्रुमे अपि पश्यन् अस्मि, तत्रापि न दृश्यते। अस्तु, तदेव। अतः अत्र देवतानाम्, एतदेव अहम् अत्र वक्तुं समापयामि विषयं, नाम देवतानां किमपि तादृशं पर्व भवति वा यस्य पर्वणः नाम अङ्गुलिग्रन्थिः इति भवति वा, अथवा यस्मिन् पर्वणि किमपि
अंगुली द्वारा काचित् परंपरा आरभ्यते वा अथवा अंगुलिग्रन्थिः इत्येव पर्वणः नाम अस्ति वा किम् एतद् इति एतदर्थं मम स्पष्टता नास्ति। अत्रत्येन विवरणेन दृष्ट्वा तु इदमेव ज्ञायते यत् अंगुल्यादिग्रन्थि इति शब्दस्य सम्बन्धः देवतानां केनचन पर्वप्रकारेण सह अस्ति तावदेव। इतोपि अधिकम् अहम् अस्मिन् विषये न जानामि महोदय। पंडिताः इतोपि येषाम् ऊर्ध्वस्तरीयं पौराणिकम् महोदय, अध्ययनं चलति भवान् अपि एतत् पण्डितः एव। न न नाम इतोपि स्तरीयम् अध्ययनं येषां पुराणेषु स्यात्। पुराणेषु एतादृशाः विषयाः भवन्ति, तत्र देवकथाः भवन्ति, देवानां विषये वर्णनं भवति। ते कदाचित् पुराणज्ञाः जानीयुः। यत् मया तु सर्वाणि पुराणानि न पठितानि, अहं तु सत्यं वदामि। कानिचन पुराणानि पठितानि सन्ति, तानि अपि मध्ये मध्ये। अतः पुराणज्ञाः अत्र प्रष्टुं शक्यन्ते, भोः देवतानाम् अङ्गुल्यादिग्रन्थि शब्दसम्बन्धः तेषां पर्वणा साकं क्वापि अस्ति वा इति अनुसन्धानस्य विषयः भवितुमर्हति महोदय। सद्य महोदय एकस्य पर्वणः नाम अपि कर्तुं शक्नुमः महोदय। हाँ, शक्यते शक्यते। अस्तु अस्तु, धन्यवादः महोदय, धन्यवादः। अस्तु समीचीनं। तर्हि अन्ये प्रश्नाः यदि स्युः वदन्तु मान्याः, अन्यथा वयं मङ्गलं कुर्मः। अग्रिमरविवासरे च मेलिष्यामः। अस्तु। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रियेजामृताय च। एवञ्च अमरकोश इत्याख्यस्य ग्रन्थस्य सप्तम एष पाठः अस्मत्क्रमे सम्पन्नतामगात्। अग्रिमे पाठे अग्रिमे रविवासरे पुनः समवेताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।